श्री शिवपुराण महात्म्य अथ प्रथमोऽध्यायः। हि सूत महाप्राज्ञ शौनकुवाच। हि सूत महाप्राज्ञ सर्वसिद्धान्तवित् प्रभो आख्याहि मे कथासारं पुराणानां विशेषतः। सदाचारस्य सद्भक्तिर्विवेको वर्धते कथं सविकारनिरासश्च सज्जनैः क्रियते कथं जीवाश्चासुरतां प्राप्ताः प्रायो घोरे कलाविः। तस्य संशोधने किं हि विद्यते परमायनं यदस्ति वस्तु परमं श्रेयसां श्रेय उत्तमं पावनं पावनानां च साधनं तद्वदाधुना। येन तत्साधनेनाशु शुद्ध्यत्तात्मा विशेषतः शिवप्राप्तिर्भवेत्तात् सदा निर्मलचेतसः। सूत उवाच। धन्यस्तं मुनिशार्दूल श्रवणप्रीतिलालसः अतो विचार्य सुधिया वच्मि शास्त्रं महोत्तमं सर्वसिद्धान्तनिष्पन्नं भक्त्यादिकविवर्धनं शिवतोषकरं दिव्यं शृणु वत्सरसायनं। कालव्यालमहात्रास विध्वंसशङ्करमुत्तमं शैवं पुराणं परमं शिवे नोक्तं पुरा मुने। सनत्कुमारस्य मुनिरुपदेशात् परादरात् व्यासेनोक्तं तु संक्षेपात् कलिजानां हिताय च। एतस्मात् परं किञ्चित् पुराणाच्छैव तो मुने न विद्यते मनः शुद्ध्यै कलिजानां विशेषतः। जन्मान्तरे भवेत् पुण्यं महत्यस्य सुधीमतः तस्य प्रीतिर्भवेत् तत्र महाभाग्यवतो मुने। एतच्छिवपुराणं हि परमं शास्त्रमुत्तमं शिवरूपं चितौ ज्ञेयं सेवनीयं च सर्वदा। पठनाच्छ्रवणादस्य भक्तिमान्नरसत्तमः सद्यः शिवपदप्राप्तिं लभते सर्वसाधनात्। तस्मात् सर्वप्रयत्नेन काङ्क्षितं पठनं नभिः तथास्य श्रवणं प्रेम्णा सर्वकामफलप्रदं। पुराणश्रवणाच्छम्भोर्निष्पापो जायते नरः भुक्त्वा भोगान् सविपुलान् शिवलोकं वाप्नुयात्। राजसूयेन यत् पुण्यम् अग्निष्टोमसतेन च तत्पुण्यं लभते शम्भोः कथाश्रवणमात्रतः। ये शृण्वन्ति मुने शैवं पुराणं शास्त्रमुत्तमं ते मनुष्या न मन्तव्या रुद्रा एव न संशयः। शृण्वतां तत्पुराणं हि तथा कीर्त्यतां च तत् पादाम्बुजरजांसेव तीर्थानि मुनयो विदुः। गन्तुनिःश्रेयसं स्थानं ये वाञ्छन्ति देहिनः
शैवं पुराणममलं भक्त्या शृण्वन्तु ते सदा। सदा श्रोतुं यच्छक्तो भवेत् स मुनिसत्तम। नियतात्मा प्रतिदिनं शृणुयाद्वा मुहूर्तकम्। यदि प्रतिदिनं श्रोतुमशक्तो मानवो भवेत्, पुण्यमासादिषु मुने शृणुयाच्छिव पुराणकम्। मुहूर्तं वा तदर्थं वा तदर्धं त्वाचणं च वा। ये शृण्वन्ति पुराणं तन्न तेषां दुर्गतिर्भवेत्। तत्पुराणं च शृण्वानः पुरुषो यो मुनीश्वर स निस्तरति संसारं दग्धा कर्ममहाटवीम्। यत्पुण्यं सर्वदानेषु सर्वयज्ञेषु वा मुने शम्भो पुराणश्रवणात् तत्फलं निश्चलं भवेत्। विशेषतः कलौ शैव पुराणश्रवणाद्रते परो धर्मो न पुंसा हि मुक्तिसाधनकृन्मुने। पुराणश्रवणं शम्भोर्नाम संकीर्तनं तथा कल्पद्रुमफलं सम्यकं मनुष्याणां न संशयः। कलौ दुर्मेधसां पुंसां धर्माचारोज्झितात्मनां हिताय विदग्धे शम्भुः पुराणाख्यसुधारसम्। एको अजरामरः स्याद्वै पिबन्नेवामृतं पुमान्। शम्भोः कथामृतं कुर्यात् कुलमेवाजरामरम्। सदा सेव्या सदा सेव्या सदा सेव्या विशेषतः। एतच्छिवपुराणस्य कथा परमपावनी। एतच्छिवपुराणस्य कथा श्रवणमात्रतः किं ब्रवीमि फलं तस्य शिवश्चित्तं समाश्रयेत्। चतुर्विंशतिसहस्रो ग्रन्थोऽयं सप्तसंहितः। भक्तित्रिकसु सम्पूर्णः शृणुयात्तं परादरात्। विद्वेषरसंहिताद्या द्वितीया रुद्रसंहिता। तृतीया शतरुद्राख्या कोटिरुद्रा चतुर्थिका। पञ्चम्युमा संहितोक्ता षष्ठी कैलाससंहिता। सप्तमी वायवीयाख्या सप्तैवं संहिता इह। ससप्तसहितं दिव्यं पुराणं शिवसंज्ञकम्। वरीवर्ति ब्रह्मतुल्यं सर्वोपरि गतिप्रदम्। एतच्छिवपुराणं हि सप्तसंहितमादरात्। परिपूर्णं पठेद्यस्तु स जीवन्मुक्त उच्यते। पुमान् ज्ञानतस्तावत् भ्रमते अस्मिन् भवे मुने। यावत् कर्णगतं नास्ति पुराणं सैवमुत्तमम्। किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहे। शैवं पुराणमेकं हि मुक्तिदानेन गर्जति। एतच्छिवपुराणस्य कथा भवति यद्गृहे। तीर्थभूतं हि तद्गेहं वसतां पापनाशनम्।
अश्वमेधसहस्राणि वाजपेयशतानि च कलाशिवपुराणस्य नार्हन्ति खलु षोडशीम् तावच्च प्रोच्यते पापी पापकृन्मुनिषत्तमम् यावच्छिवपुराणं हि न शृणोति सुभक्तितः गङ्गाद्याः पुण्यनद्यश्च सप्तपुर्यो गया तथा एवच्छिवपुराणस्य समतां यान्ति न क्वचित् नित्यं शिवपुराणस्य श्लोकार्धमेव च स्वमुखेन पठेत् भक्त्या यतीक्षेत परमां गतिम् एतच्छिवपुराणं यो वाचयेतर्थतो अनिशम् पठेद्वा प्रीतितो नित्यं स पुण्यात्मा न संशयः अन्तकाले हि यश्चैनं शृणुयात् भक्तितः सुधी सुप्रसन्नो महेशानस्तस्मै यच्छति सम्पदम् एतच्छिवपुराणं यः पूजे नित्यमादरात् स भुक्तेहाखिलान् कामानन्ते शिवपदं लभेत् एतच्छिवपुराणस्य नित्यमतन्द्रितः पट्टवस्त्रादिना सम्यक् सत्कारं स सुखी सदा शैवं पुराणममलं शैव सर्वस्वमादरात् सेवनीयं प्रयत्नेन परत्रेह सुखेप्सुना चतुर्वर्गप्रदं शैवं पुराणममलं परम् श्रोतव्यं सर्वदा प्रीत्या पठितव्यं विशेषतः वेदेतिहासशास्त्रेषु परं श्रेयस्करं महत् शैवं पुराणं विज्ञेयं सर्वथा हि मुमुक्षुभिः शैवं पुराणमिदमात्मवेदां वरिष्ठं सेव्यं सदा परमवस्तुसता समर्च्यम् तापत्रयाभिशमनं सुखदं सदैव प्राणप्रियं विधि हरीशमुखामराणाम् वन्दे शिवपुराणं हि सर्वदाहं प्रसन्नधीः शिवः प्रसन्नतां यायात् दद्यात् स्वपदयोरतिम् इत्श्रीस्कान्दे महापुराणे शिवपुराणमाहात्म्ये तन्महिमवर्णनं नाम प्रथमोऽध्यायः। ॐ नमः शिवाय। अथ द्वितीयोऽध्यायः। शौनक उवाच सूत महाभागधन्यस्त्वं परमार्थवित् अद्भुतेयं कथा दिव्या श्राविता कृपया हि नः अगौघविध्वंसकरी मनः शुद्धिविधायिनी शिवसन्तोषजननी कथेयं नः श्रुताद्भुता एतत्कथा समानं न भुवि किञ्चित् परात् परम् निश्चयेनेति विज्ञातमस्माभिः कृपया तव के विशुध्यन्त्यनया कथया पापिनः कलौ वदतान् कृपया सूत कृतार्थं भुवनं कुरु। सूत उवाच ये मानवाः पापकृतो दुराचाररताः खलाः
कामादिनिरता नित्यं ते अपि शुध्यन्त्यनेव वै। ज्ञानयज्ञः परो अयं वै मुक्तिप्रदः सदा। शोधनः सर्वपापानां शिवसन्तोषकारकः। तृष्णाकुलाः सत्यहीनाः पितृमातृविदूषकाः। दाम्भिका हिंसका ये च ते अपि शुध्यन्त्यनेन वै। स्ववर्णाश्रमधर्मेभ्यो वर्जिता मत्सरान्विताः। ज्ञानयज्ञेन ते अनेन सम्पुनन्ति कलावपि। छलछद्मकरा ये च क्रूराः सुनिर्दयाः। ज्ञानयज्ञेन ते अनेन सम्पुनन्ति कलावपि। ब्रह्मस्वपुष्टाः सततं व्यभिचाररताश्च ये। ज्ञानयज्ञेन ते अनेन सम्पुनन्ति कलावपि। सदा पापरता ये च ये शठाश्च दुराशयाः। ज्ञानयज्ञेन ते अनेन सम्पुनन्ति कलावपि। मलिना दुर्धियो अशान्ता देवता द्रव्यभोजिनः। ज्ञानयज्ञेन ते अनेन सम्पुनन्ति कलावपि। पुराणस्यास्य पुण्यं सन्महापातकनाशनं। भुक्तिमुक्तिप्रदं चैव शिवसन्तोषहेतुकम्। अत्रैवोदाहरन्ति ममितिहासं पुरातनं। यस्य श्रवणमात्रेण पापाः निर्भवत्यलम्। आसीत् किरातनगरे ब्राह्मणो ज्ञानदुर्बलः। दरिद्रो रसविक्रेता वेदधर्मपराङ्मुखः। सन्ध्यास्नानपरिभ्रष्टो वैश्यवृत्तिपरायणः। देवराज इति ख्यातो विश्वस्तजनवञ्चकः। सविप्रान् क्षत्रियान् वैश्यान् शूद्रांश्चापि तथा परान्। हत्वा नानाभिषेणैव तत्तद्धनमपाहरत्। अधर्मात् बहुवित्तानि पश्चात्तेनार्जितानि वै। न धर्माय धनं तस्य स्वल्पञ्चापीह पापिन। एकदैकतडागे स्नातुं यातो महीसुरः। वेश्यां शोभावतीं नाम दृष्ट्वा तत्रातिविह्वलः। स्ववशं धनिनं विप्रं ज्ञात्वा हृष्टात् सुन्दरी। वार्तालापेन तच्चित्तं प्रीतिमत्समजायत। स्त्रियं कर्तुं सतां मेने पतिं कर्तुं च सा तथा। एवं कामवशो भूत्वा बहुकालं विजह्रतुः। आसने शयने पाने भोजने क्रीडने तथा। दम्पतीव सदा द्वौ वव्रता ते परस्परं। मात्रा पित्रा तथा पत्न्या वारितोऽपि पुनः पुनः। नामन्यत् वचस्तेषां पापवृत्तिपरायणः। एकदेश्यावशात् रात्रौ मातरं पितरं वधूं।
प्रसुप्तान्यवधीत् दुष्टो धनं तेषां तथा हरत् आत्मनीनं धनं यच्च पित्रादीनां च तथा धनं वेश्यायै दत्तवान् सर्वं कामी तद्गतमानसः सोऽभक्ष्य भक्षकः पापी मदिरापानलालसः एकपात्रे सदा भोक्षीत स वेश्यो ब्राह्मणाधमः कदाचिद्दैव योगेन प्रतिष्ठानमुपागतः शिवालयं ददर्शासौ तत्र साधुजनावृतम् स्थित्वा तत्र च विप्रो असौ ज्वरेणातिप्रपीडितः शुश्राव सततं शैवीं कथां विप्रमुखोद्गतां देवराजस्य मासान्ते ज्वरेण पीडितो मृतः बद्धोऽयं भटैः पाशैर्नीतां यमपुरं बलात् बद्धोऽयं भटैः पाशैर्नीतोऽयं पुरं बलात् तावच्छिवगणाः शूलाञ्चित्पाळयः भस्मभासित सर्वाङ्गा रुद्राक्षाञ्चितविग्रह शिवलोकात् समागत्य कृत्ता यमपुरीं ययुः ताडयित्वा तु तद्दूतांस्तर्जयित्वा पुनः पुनः देवराजं समामोच्य विमाने परमाद्भुते उपवेश्य यदा दूता कैलासं गन्तुमुत्सुकाः तदा यमपुरी मध्ये महाकोलाहलो अभवत् धर्मराजस्तु तं श्रुत्वा स्वालयाद् बहिरागमत् दृष्ट्वाथ चतुरो दूतान् साक्षात् रुद्रानिवापरान् पूजयामास धर्मज्ञो धर्मराजो यथाविधि ज्ञानेन चक्षुषा सर्वं वृत्तान्तं ज्ञातवान् यमः न भयात् पृष्टवान् किञ्चित् शम्भोर्दूतान् महात्मना पूजिता प्रार्थितास्ते वै कैलासमगमंस्तदा ददुः शिवाय साम्बाय तं दयावारिराशये धन्या शिवपुराणस्य कथा परमपावनी यस्याः श्रवणमात्रेण पापीयानपि मुक्तिभाक् सदाशिवमहास्थानं परं धाम परं पदम् यदाहुर्वैदविद्वांसः सर्वलोकोपरि स्थितं ब्राह्मणा क्षत्रिया वैश्याः शूद्रा अन्येऽपि प्राणिनः हिंसिता धनलोभेन बहवो येन पापिना मातृपितृवधूहन्त्या वेश्यागामी च मद्यपः देवराजो द्विजस्तत्र गत्वा मुक्तो अभवच्छडात् इति श्री स्कान्दे महापुराणे शिवपुराणमाहात्म्ये देवराजमुक्तिवर्णनं नाम द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः
शौनकुवाच सूत सूत महाभाग सर्वज्ञोऽसि महामते त्वत्प्रसादात् कृतार्थोऽहं पुनः पुनः इतिहासमिमं श्रुत्वा मनो मे अतीव मोदते अन्यामपि कथां शम्भोर्वेदप्रेमविवर्धिनां नामृतं पिबतां लोके मुक्तिः क्वापि सभाज्यते शम्भोः कथासुधापानं प्रत्यक्षं मुक्तिदायकम् धन्या धन्या कथा शम्भोस्त्वं धन्यो धन्य एव च यदा कर्णनमात्रेण शिवलोकं व्रजेन्नरः श्रुतुवाच शृणु शौनक वक्ष्यामि त्वदग्रे गुह्यमप्युत यतस्त्वं शिवभक्ता नामग्रणीर्वेदवित्तमः समुद्रनिकटे देशे ग्रामो वास्कलसंज्ञकः वसन्ति यत्र पापिष्ठा वेदधर्मोज्झिता जना दुष्टा दुर्विषयात्मानो निर्दैवा जिहवृत्तयः कृषीवलाः शस्त्रधराः परस्त्रीभोगिनः खलाः ज्ञानवैराग्यसद्धर्मं न जानन्ति परं हि ते कुकथाश्रवणाढयेषु निरताः पशुबुद्धयः अन्ये वर्णाश्च कुधियाः स्वधर्मविमुखाः खलाः कुकर्मनिरता नित्यं सदा विषयिणश्च ते स्त्रियः सर्वाश्च कुटिला स्वैरिण्यः पापलालसाः कुधियोऽव्यभिचारिण्यः सद्वृत्ताचारवर्जिताः एवं कुजनसंवासे ग्रामे भास्कलसङ्गीते तत्रैको बिन्दुगो नाम विप्र आसीन्महाधमः सदुरात्मा महापापी सुदारोऽपि कुमार्गगः वेश्यापतिर्बभूवाथ कामाकुलितमानसः सपत्नीं चञ्चुलां नाम हित्वा नित्यं सुधर्मणीं रेमे स वेश्यया दुष्टः स्मरवाणप्रपीडितः एवं कालो व्यतीयाय महास्तस्य कुकर्मिणः सा स्वधर्मभयात् क्लेशात् स्मर्तापि चञ्चुला अथ तस्याङ्गना सापि प्ररूढ नवयौवन यस्मरावेशा स्वधर्माद्विररामः जोरणसङ्गता रात्रौ रेमे पापेन गुप्ततः पतिदृष्टिं वञ्चयित्वा भ्रष्टसत्त्वा कुमार्गगा कथाचितां दुराचारां सपत्नीं चञ्चुलां मुने जोरणसङ्गतां रात्रौ ददर्श स्मर बिह्वलाम् दृष्ट्वा तां दूषितां पत्नी कुकर्माशक्तमानसां जोरणसङ्गतां रात्रौ क्रोधात् रुद्राववेगता तमागतं गृहे दुष्टमाज्ञाय बिन्दुगं पलायितो द्रुतं जारो वेगतश्छद्मवान् स वै
अथ स बिन्दुगः पत्नीं गृहीत्वा सदुराशयः मुष्टिबन्धेन सन्तर्ज्य पुनः पुनरताडयत्। सा नारी ताडिता भर्त्रा चञ्चुला स्वैरिणी खला कुपिता निर्भया प्राय स्वपतिं बिन्दुगं खलम्। चञ्चुलोवाच भवान् प्रतिदिनं कामं रमते विष्ययाकुधी मां विहाय स्वपत्नीं च युवतीं पतिसेविनीं रूपवत्या युवत्याश्च कामाकुलितचेतसः विना पतिविहारं स्यात् का गतिर्मे भवान् वदेत्। अहं महारूपवती नवयौवनविह्वला कथं सहे कामदुःखं तव सङ्गं विनार्तधी। सूतुवाच इत्युक्तः शतया मूर्खो मूढधीर्ब्राह्मणो वधमः प्रोवाच बिन्दुगः पापी स्वधर्मविमुखः खलः। बिन्दुगुवाच सत्यमेतत्युक्तं हि कामव्याकुलचेतसा हितं वक्ष्यामि तस्मात् ते शृणु कान्ते भयं त्यज। जौरैर्विहर नित्यं त्वं चेतसा निर्भयेन वै धनमाकर्षतेभ्यो हि दत्त्वा तेभ्यः परां रतिं तद्धनं देहि सर्वं मे विस्यात् संसक्तचेतसा महत्स्वार्थं भवेन्नूनं तवापि च ममापि च। सूतुवाच इति भर्तृवचः श्रुत्वा चञ्चुला तद्वधूश्च तथेति भर्तृवचनं प्रतिजगाह्य हृष्टधी कृत्वैवं समयं तौ वै दम्पती दुष्टमानसौ कुकर्मनिरतौ जातौ निर्भयेन कुचेतसा एवं तयोस्तु दाम्पत्योर्दुराचारप्रवृत्तयोः महान् कालो व्यतीयाय निष्फलो मूढचेतसो अथ विप्रः सकुमतिर्बिन्दुगो वृषलीपतिः कालेन निधनं प्राप्तो जगाम नरकं खलः भुक्त्वा नरकदुःखानि बह्वहानि समूढधी विन्ध्ये अभवत् पिशाचो हि गिरौ पापी भयङ्कर मृते भर्तरि तस्मिन् वै दुराचारे अथ बिन्दुगे उवास स्वगृहे पुत्रैश्चिरकालं विमूढधी एवं विहरति जारैः सा नारी चञ्चुलहया आसीत् कामरता प्रीता किञ्चिदुत्क्रान्तयौवना एकदा दैवयोगेन सम्प्राप्ते पुण्यपर्वणि सा नारी बिन्दुभिः सार्धं गोकर्णं क्षेत्रमाययौ प्रसङ्गात् सा तदा गत्वा कस्मिंश्चित् तीर्थपाथसि सस्नौ सामान्यतो यत्र तत्र बभ्राम बन्धुभिः देवालये अथ कस्मिंश्चित् दैवज्ञमुखतः शुभां शुश्रावसत्कथां शम्भोः पुण्यां पौराणिकीं च सा योषितां जारशक्तानां नरके यमकिङ्किरा
तप्तलोहपरिघं क्षिपन्ति स्मरमन्दिरे इति पौराणिकेनोक्तां श्रुत्वा वैराग्यवर्धिनी कथामासीद्भयोगिद्विग्रा च कम्पे तत्र सा च वै कथासमाप्तौ सा नारी निर्गतेषु जनेषु च भीता रहसितं प्राह शैवं संवाचकं द्विजम् चञ्चुलोवाच ब्रह्मंसं शृण्वसद्व्रतमजानन्त्या स्वधर्मक श्रुत्वा मामुद्धर स्वामिन् कृपां कृत्वा तुलामपि चरितं शूलवर्णं पापं मया मूढधिया प्रभो नीतं चल्यतः सर्वं यौवनं मदनान्धया श्रुत्वेदं वचनं ते अद्य वैराग्यरसजृम्भितं जाता महाभया साहं सकं पातवियोगिका धिङ्मां मूढधियं पापां काममोहितचेतसं निन्द्याः दुर्विषया मक्षक्तां विमुखीः स्वधर्मतः यदल्पस्य सुखस्यार्थे यस्वकार्यस्य विनाशनं महापापं कृतं घोरमजानन्त्यतिकष्टदम् यस्यामि दुर्गतिं कां घोरां हा कष्टदायिनीं कोऽज्ञो यास्यति मां तत्र कुमार्गरतमानसां मरणे यमदूतांस्तान् कथं द्रक्ष्ये भयङ्करान् कथं पाशैर्बलात् कण्ठे बध्यमाना धृतिं लभे कथं सहिष्ये नरके खण्डशो देहकृन्तनं यातनां तत्र महतीं दुःखदां च विशेषतः दिवाचेष्टामिन्द्रियाणां कथं प्राप्स्यामि शोचति रात्रौ कथं लभिष्ये अयं निद्रां दुःखपरिप्लुता हा हतास्मि च दग्धास्मि विदीर्ण हृदयास्मि च सर्वथाहं विनष्टास्मि व्यपापिनी सर्वथाप्यहं हा विधे मां महापापे दत्त्वा दुष्ये मुषीं हठात् औपतियत् स्वधर्माद्वै सर्वसौख्यकरादहो शूलप्रोतस्य शैलग्रात्पतस्तुङ्गतो द्विज यद्दुःखं देहिनो घोरं तस्मात् कोटिगुणं मम अश्वमेधशतं कृत्वा गङ्गा स्नात्वा शतं समा न शुद्धिर्जायते प्रायो मत्पापस्य गरीयसा किं करोमि क्व वक्ष्यामि कं वा शरणमाश्रये कस्त्रायते मां लोके अस्मिन् पतन्ति नरकार्णवे त्वमेव मे गुरुर्ब्रह्मस्त्वं माता त्वं पितासि च उद्धरोद्धर मां दीनां त्वमेव शरणं गताम् सूतुवाच इति सञ्जातनिर्वेदां पतितां चरणद्वये उत्थाय कृपया धीमान् बभाषे ब्रह्मणाशयि
इत्श्रीस्कन्दे महापुराणे शिवपुराणमाहात्म्ये चञ्चूलवैराग्यवर्णनं नाम तृतीयोऽध्यायः। ॐ नमः शिवाय। ॐ नमः शिवाय। अथ चतुर्थोऽध्यायः। ब्राह्मणोवाच दिष्ट्या काले प्रबुद्धा शिशिवानुग्रहतो वराम् इमां शिवपुराणस्य श्रुत्वा वैराग्यवत्कथां मा भैषीर्द्विजपत्नी तं शिवस्य शरणं व्रज शिवानुग्रहतः सर्वं पापं सद्यो विनश्यति। वक्ष्यामि ते परं वस्तु शिवकीर्तिसमन्वितं भविष्यति गतिर्येन सर्वदा ते सुखावः। सत्कथा श्रवणादेव ते जाता ते मतिरीदृशी पश्चात्तापान्विता शुद्धा वैराग्यं विषयेषु च पश्चात्तापः पापकृतां पापानां निष्कृतिः परा। सर्वेषां वर्णितं सद्भिः सर्वपापविशोधनं पश्चात्तापेनैव शुद्धिः प्रायश्चित्तं करोति सः। यथोपदिष्टं सद्भिर्हि सर्वपापविशोधनं प्रायश्चित्तमधिकृत्य विधिवन्निर्भयः पुमान् न याति सुगतिं प्रायः पश्चात्तापेन संशयः। एतच्छिवपुराणस्य कथाश्रवणतो यथा जायते चित्तशुद्धिर्हि न तथान्यैरुपायतः। शोध्यमानं दर्पणं हि यथा भवति निर्मलं तथैकथया चेतो विशुद्धिं यात्यसंशयं। विशुद्धे चेतसि शिवो नृणां तिष्ठति साम्बिकः ततो याति विशुद्धात्मा शाम्बशम्भोः परं पदम्। अतः सर्वस्य वर्गस्यैतत्कथासाधनं मतम्। एतदर्थं महादेवो निर्ममे त्वाग्रहादिमां कथयासीत्यति ध्यानमनया गिरिजापते। ध्यानाज्ञानं परं तस्मात् कैवल्यं भवति ध्रुवम्। असिद्धशङ्करध्यानं कथमेव शृणोति यः स प्राप्यान्यभवे ध्यानं शम्भोर्याति परां गतिम्। एतत्कथाश्रवणतः कृत्वा ध्यानमुमापतेः ते पश्चात्तापिनः पापा बहवः सिद्धिमागताः। सर्वेषां श्रेयसां बीजं सत्कथाश्रवणं नृणाम्। यथावद्वर्तम समाराध्यं भवबन्धगदापहम्। कथाश्रवणतः शम्भोर्मननाच्च ततो हृदा निदिध्यासनतश्चैव चित्तशुद्धिर्भवत्यलम्। अतो भक्तिर्महेशस्य पुत्राभ्यां भवति ध्रुवम्। तदनुग्रहतो दिव्या ततो मुक्तिर्भवति
मुक्तिर्न संशयः। तद्विहीनः पशुर्गेयो मायाबन्धन शक्तधी। संसारबन्धनानैव मुक्तो भवति स ध्रुवम्। अतो हि द्विजपत्नी तं विषयेभ्यो निवृत्तधी। शृणु शम्भोः कथां चैतां भक्त्या परमपावनी। शृण्वन्त्या सत्कथामेतां शङ्करस्य परात्मनः। शुद्धिमेष्यति चेतस्ते ततो मुक्तिं वाप्स्यसि। ध्यायतः शिवपादाब्जं ते चेतसा निर्मलेन वै। एकेन जन्मना मुक्तिः सत्यं सत्यं वदाम्यहम्। सूत उवाच इत्युक्ता स द्विजवरो वरः शैव कृपार्दधी। तृष्णीं बभूव शुद्धात्मा शिवध्यानपरायणः। अथ बिन्दुगपत्नी सा चञ्चुलाः या प्रसन्नधी। इत्युक्ता तेन विप्रेण समासीत् बाष्पलोचना। पपातारं द्विजेन्द्रस्य पादयोस्तस्य हृष्टधी। चञ्चुला साञ्जलिः सा च कृतार्थास्मीत्य भाषत। अथ सेत्थाय सातङ्का गदाक्षरम्। तमुवाच महाशैवं द्विजं वैराग्ययुक्सुधीः। चञ्चुलोवाच ब्रह्मन् सैव वरस्वामिन् धन्यस्त्वं परमार्थदिक्। परोपकारनिरतो वर्णनीयः सुसाधुषु। उद्धरोद्धर मां साधो पतन्तीं नरकाणवे। श्रुतायां सुकथां शैवीं पुराणार्थ विजृम्भिताम्। विरक्तधीरहं जाता विषयेभ्यश्च सर्वतः। सुश्रद्धा महती ह्येतत् पुराणश्रवणे अधुना। सूत उवाच इत्युक्त्वा साञ्जलिः सा वै सम्प्राप्य तदनुग्रहम्। तत्पुराणं श्रोतुकामतिष्ठत्सेवने रता। अथ सैव वरो विप्रस्तस्मिन्नेव स्थलं सुधी। सत्कथां श्रावयामास तत्पुराणस्य तां स्त्रियम्। इत्थं तस्मिन् महाक्षेत्रे तस्मादेव द्विजोत्तमात्। कथां शिवपुराणस्य सा शुश्रावमहोत्तमाम्। भक्तिज्ञानविरागाणां वर्धिनीं मुक्तिदायिनीं। बभूव सुकृतार्था सा श्रुत्वा तां सत्कथा परां। सद्गुरोस्तस्य कृपया शुद्धचित्ता
शक्ता च सदृतं शिवानुग्रहतः ध्यानमवापः इत्थं सद्गुरुमाश्रित्य सा प्राप्त शिवसन्मतिः दध्यो मुहुर्मुहुः शम्भोश्चिदानन्दमयं वपुः स्नात्वा तीर्थजले नित्यं जटावल्कलधारिणी भस्मोद्धूलितसर्वाङ्गी रुद्राक्षकृतभूषणा शिवनाम जपाशक्ता वाग्यतामितभोजना गुरुपदिष्टमार्गेण सा शिवं शमतोषयत् एवं तस्याश्च चञ्चुलायाः कुर्वन्त्या ध्यानमुत्तमम् बहुकालो व्यतीयाय शम्भोस्तत्रैव शौनक अथ कालेन पूर्णेन भक्तित्रिकसमन्विता समुत्ससर्ज देहं स्वमनायासेन चञ्चुला विमानं द्रुतमायान्तं प्रेषितं त्रिपुरारिणा दिव्यं स्वगणसंयुक्तं नानाशोभासमन्वितम् अथ तत्र समारूढ महेशानुचरैर्वरैः नीता शिवपुरीं सद्यो धस्तः सर्वमलाचसा दिव्यरूपधरा दिव्यावयवशालिनी चन्द्रार्धशेखरा गौरी विलसदिव्यभूषणा गत्वा तत्र महादेवं सा ददर्श त्रिलोचनं विष्णुब्रह्मादिभिर्देवैः सेव्यमानं सनातनम् गणेश भृङ्गिनन्दीश वीरभद्रेश्वरादिभिः उपास्यमानं सद्भक्त्या कोटिसूर्यसमप्रभ नीलग्रीवं पञ्चवक्त्रं त्रयम्बकं चन्द्रशेखरं वामाङ्गे बिभ्रतं गौरी विद्युत्पुञ्जसम्प्रभां कर्पूरगौरं गौरीशं सर्वालङ्कारधारिणं सितभस्मलसदेहं सितवस्त्रं महोज्ज्वलं दष्ट्वैवं शङ्करं नारी सा मुमोदाति चञ्चुला सुसम्भ्रमान् महाप्रीता प्रणनाम पुनः पुनः साञ्जलिः सा मुदा प्रेम्णा सन्तुष्टा च विनीतिका आनन्दाश्रुजलैर्युक्ता रोमहर्षसमन्विता अथ सा वै करुणया पार्वत्या शङ्करेण च समानीतोपकण्ठं हि सुदृष्ट्या च विलोकिता पार्वत्या सा कृता प्रीत्या ससखी दिव्यरूपिणी दिव्यसौख्यान्विता तत्र चञ्चुला बिन्दुगप्रिया तस्मिन् लोके परानन्द घनज्योतिषी शाश्वते लब्ध्वा निवाससमचलं लेभे
सुखमनाहतम् लब्ध्वा निवासमचलं लेभे सुखमनाहतम्। इति श्रीस्कान्दे महापुराणे शिवपुराणमाहात्म्ये चञ्चूलसद्गतिवर्णनं नाम चतुर्थोऽध्यायः। ॐ नमः शिवाय। अथ पंचमोऽध्यायः। शौनक उवाच सूत महाभागधन्यस्त्वं शिवशक्तधी श्रावितेयं कथास्माकमद्भुता भक्तिवर्धिनी। तत्र गत्वा किं चकार चञ्चूला प्राप्तसद्गतिः। तत्त्वं वद विशेषेण तत्पतेश्च महामते। सूत उवाच सा कदाचिदुमां देवीमुपगम्य प्रणम्य च सुतष्टावकरौ बद्ध्वा परमानन्दसम्प्लुता। चञ्चूलोवाच गिरिजे स्कन्दमातस्त्वं सेविता सर्वदा नरैः। सर्वसौख्यप्रदे शम्भुप्रिये ब्रह्मस्वरूपिणि। ब्रह्मादिभिः सेव्या सगुणा निर्गुणापि च त्वामाद्या प्रकृतिः सूक्ष्मा सच्चिदानन्दरूपिणी। सृष्टिस्थितिलयकरी त्रिगुणा त्रिसुरालया। ब्रह्मा विष्णु महेशानां सुप्रतिष्ठितकरा परा। सूत उवाच इति स्तुत्वा महेशीं तां चञ्चूला प्राप्तसद्गतिः। विररामनतस्कन्धा प्रेमपूर्णाश्रुलोचना। ततः सा करुणाविष्टा पार्वती शङ्करप्रिया। तामुवाच महाप्रीत्या चञ्चूलां भक्तवत्सला। पार्वत्युवाच चञ्चूले सखि सुप्रीतानया स्तुत्यास्मि सुन्दरी। किं याचसे वरं ब्रूहि नो देयं विद्यते तव। सूत उवाच इत्युक्ता सा गिरिजया चञ्चूला सुप्रणम्य तां। पर्यप्रक्षत सुप्रीत्या साञ्जलिर्नतमस्तका। चञ्चूलोवाच मम भर्ताधुना क्वास्ते नैव जानीम तद्गतिं। तेन युक्ता यथाहं वै भवामि गिरिजे अनघे। तथैव कुरु कल्याणी कृपया दीनवत्सले। महादेवी महेशानि भर्त्रा मे वृषलीपतिः। मत्तः पूर्वं मृतः पापी न जाने कां गतिं गतः। सूत उवाच इत्याकर्ण्य वचस्तस्याश्च चञ्चूलाया हि पार्वती। प्रत्युवाच सुसम्प्रीत्या गिरिजानयवत्सला। गिरिजोवाच सुते भर्ता विन्दुगाह्यो महापापी दुराशयः। वेश्याभोगी महामूढो मृत्वा स नरकं गतः।
नरकदुःखानि विविधान्यमितासमाः पापशेषेण पापात्मा विन्ध्यये जातः पिशाचकः इदानीं स पिशाचोऽस्ति नानाक्लेशसमन्वितः तत्रैव भातभुक्तुष्टः सर्वकष्टहः सदा। सूत उवाच इति गौर्या वचः श्रुत्वा चञ्चुला सा शुभव्रता पतिदुःखेन महता दुःखितासि तदा किल समाधाय ततश्चित्तं सुप्रणम्य महेश्वरीं पुनः पप्रच्छ सा नारी हृदयेन विधूयता। चञ्चुलोवाच महेश्वरी महादेवी कृपां कुरु ममोपरि समुद्धर पतिं मे अद्य दुष्टकर्मकरं खलम् केनोपायेन मे भर्ता पापात्मा सकुबुद्धिमान् सद्गतिं प्राप्नुयात् देवी तत्त्वदाशु नमोऽस्तु ते। सूत उवाच इत्याकर्ण्यवचस्तस्या पार्वती भक्तवत्सला प्रत्युवाच प्रसन्नात्मा चञ्चुलां स्वसखीं च तां। पार्वत्युवाच शृणुयाद्यदि ते भर्ता पुण्या शिवकथां परां निस्तीर्य दुर्गतिं सर्वां सर्गति प्राप्नुयादिति। इति गौर्या वचः श्रुत्वा मृताक्षरमथादरात् कृताञ्जलिर्नतस्कन्धा प्रणनाम पुनः पुनः तत्कथाश्रवणं भर्तुः सर्वपापविशुद्धये सद्गतिप्राप्तये चैव प्रार्थयामास तां स तदा। सूत उवाच तया मुहुर्नार्या प्रार्थ्यमाना शिवप्रिया गौरी कृपान्वितासीत् सा महेशी भक्तवत्सला अथ तुम्बरूमाहूय शिवसत्कीर्तिगायकं प्रीत्या गन्धर्वराजं हि गिरिकन्येदं ब्रवीत्। गिरिजोवाच हे तुम्बरो शिवप्रीत मम मानसकारक सहानिया विन्ध्यशैलं भद्रं ते गच्छ सत्वरम् आस्ते तत्र महाघोरः पिशाचो अतिभयङ्करः तद्वृत्तं शृणु सुप्रीत्यादितः सर्वं ब्रवीमि ते। पुरा भवे पिशाचः स बिन्दुगाह्यो अभवद्विजः आस्या नार्या पतिर्दुष्टो मत्सख्या वृषलीपतिः स्नानसन्ध्याक्रियाहीनो अशौचः क्रोधविमूढधी दुर्भक्षी सज्जनद्वेषी दुष्परिग्रहकारकः हिंसकः शस्त्रधारी च सभ्यहस्तेन भोजनी दीनानां पीडकः क्रूरः परवेश्मप्रदीपकः चाण्डालाभिरतो
नित्यं वेश्या भोगी महाकलः स्वपत्नी त्यागकृत् पापी दुष्टसङ्करतस्तदा तेन वेश्या कुसङ्गेन सुकृतं नाशितं महत् वित्तलोभेन महिषी निर्भया जारिणी कृता आमृत्यो सदुराचारी कालेन निधनं गतः ययोऽयं पुरं घोरं भोगस्थानं हि पापिनां तत्र भुक्त्वा स दुष्टात्मा नरकानि बहूनि च इदानीं स पिशाचोऽस्ति विन्ध्यै पापभुक्खलः तस्याग्रे परमां पुण्यां सर्वपापविनाशिनीं दिव्यां शिवपुराणस्य कथां कथय यत्नतः द्रुतं शिवपुराणस्य कथाश्रवणतः परात् सर्वपापविशुद्धात्मा हास्यति प्रेततां च शः मुक्तं च दुर्गतेस्तं वै बिन्दुगं तं पिशाचकं मदाज्ञया विमानेन समानय शिवान्तिकं सूतुवाच इत्यादिष्टो महेशान्या गन्धर्वेन्द्रश्च तुम्बुरुः मुमुदे अतीव मनसि भाग्यं निजमवर्णयत् आरुह्य सुविमानं सप्रससत्या तत्प्रियया सह ययौ विन्ध्याचले सोऽरं यत्रास्ति नारदप्रियः तत्रापश्यत् पिशाचं तं महाकायं महाहनुं प्रशसन्तं रुदन्तं च वल्गन्तं विकटाकृतिं वलाज्यग्राहं तं पाशैः पिशाचं चाति भीकरं तुम्बरु शिवसत्कीर्तिर्गायकश्च महाबली अथो शिवपुराणस्य वाचनार्थं स तुम्बरुः निश्चित्य रचनां चक्रे महोत्सवसमन्वितां पिशाचं तारितुं देव्याः शासनात् तुम्बरुर्गता विन्ध्याशिवपुराणं च यत्रिं श्रावयितुं परम् इति कोलाहलो जातः सर्वलोकेषु वै महान् तत्र तच्छ्रवणार्थाय ययुर्देववर्षयो द्रुतं समाजस्तत्र परमो अद्भुतश्चासीत् चासीच्छुभावः तेषां शिवपुराणस्यागतानां श्रोतुमादरात् पिशाचमथ तं पाशैर्बद्ध्वा समुपवेश्य च तुम्बरुर्वल्लकीहस्तो जगौ गौरीपते कथाम् आरभ्य संहितामाद्यां सप्तमी संहितावधि स्पष्टं शिवपुराणं हि समाहात्म्य समावदत् श्रुत्वा शिवपुराणं तु सप्तसंहितमादरात् बभूवुः सुकृती
सुकृतीर्थास्ते सर्वे श्रोतार एव हि सपिशाचो महापुण्यं श्रुत्वा शिवपुराणकम् विधूय कलुषं सर्वं जहौ पैशाचिकं वपुः दिव्यरूपो बभूवाशु गौरवर्णः श्रितांशुकः सर्वालङ्कारदीप्ताङ्गस्त्रिनेत्रश्चन्द्रशेखरः दिव्यं दिव्यवपुर्भूत्वा तया न निजकान्तया जगौ स्वयमपि श्रीमाश्चरितं पार्वतीपते तद्वधूमति सन्दृष्ट्वा सर्वे देवर्षयश्च ते बभूवुर्विस्मिताश्चित्ते परमानन्दसंयुताः सुकृतार्था महेशस्य श्रुत्वा चरितमद्भुतं स्वं स्वं धाम ययुः प्रीत्या संसन्तः शङ्करं यशः बिन्दुगः सोऽपि दिव्यात्मा सुविमानस्थितः सुखी स्वकान्तापाशर्गः श्रीमाच्छुश्रुमाच्छु शुभे अतीव खस्थितः अथ गायन् महेशस्य सुगुणान् सुमनोहरान् सुतुम्बरुर्जगामाशु शकान्तः शङ्करं पदं सुसत्कृतो महेशेन पार्वत्या च स बिन्दुकः स्वगणश्च कृतः प्रीत्या साभवद्गिरिजा सखी तस्मिन् लोके परानन्दे घनज्योतिषिः शाश्वते लब्ध्वा निवासमचलं लभेते परमं सुखम् इत्येतत् कथितं पुण्यमितिहासं समघापहम् शिवाशिवपरानन्दं निर्मलं भक्तिवर्धनम् य इदं शृणुयाद्भक्त्या कीर्तयित्वा समाहितः स भुक्त्वा विपुलान् भोगानन्ते मुक्तिं वाप्नुयात् इति श्रीस्कन्दे महापुराणे शिवपुराणमाहात्म्ये बिन्दुकसद्गतिवर्णनं नाम पंचमोऽध्यायः। सूत महाप्राज्ञ व्यासशिष्य नमोऽस्तुते। शौनक उवाच अथ षष्ठोऽध्यायः। सूत महाप्राज्ञ व्यासशिष्य नमोऽस्तुते। धन्यस्त्वं शैव ववर्योऽसि वर्णनीय महद्गुणः। श्रीमच्छिवपुराणस्य श्रवणस्य विधिं वद येन सर्वं लभश्रोता सम्पूर्णं फलमुत्तमम्। सूत उवाच अथ ते सम्प्रवक्ष्यामि सम्पूर्णफलहेतवे विधिं शिवपुराणस्य शौनकश्रवणे मुने। दैवज्ञं च समाहूय सन्तोष्य च जनान्वितः मुहूर्तं शोधयेच्छुद्धं निर्विघ्नेन समाप्यते। वार्ता प्रेष्य प्रयत्नेन देशे देशे च सा शुभा भविष्यति कथा शैवी आगन्तव्या
शुभार्थिभिः दूरे हरिकथाः केचित् दूरे शङ्करकीर्तनाः स्त्रियः शूद्रादयो ये च बौद्धस्तेषां भवेद्यतः देशे देशे सम्भवा ये कीर्तनश्रवणोत्सुकाः तेषामानयनं कार्यं तत्प्रकारार्थमादरात् भविष्यति समाजो अत्र साधूनां परमोत्सवः पारायणे पुराणस्य शैवस्य परमाद्भुता श्रीमच्छिवपुराणस्य ह्यरसपानाय चादरात् आयान्तरं भवन्तस्य कृपया प्रेम तत्पराः नावकाशो यदि प्रेम्णा गन्तव्यं दिनमेककम् सर्वथा गमनं कार्यं दुर्लभा च क्षणस्थितिः तेषामाह्वानमेकं हि कार्यं सविनयं मुदा आगतानां च तेषां हि सर्वथा कार्ये आदरः शिवालये च तीर्थे वा वने वापि गृहे अथवा कार्यं शिवपुराणस्य श्रवणस्थलमुत्तमम् कार्यं संशोधनं भूमिर्लेपनं धातुमण्डनं विचित्रा रचना दिव्या महोत्सवपुरस्सरं ग्रहोपस्करमुद्धृत्य निखिलं तद्योग्यकम् एकान्ते ग्रहकोणे चादृशे निवेशयेत् कर्तव्यो मण्डपो अत्युच्चैः कादलीस्तम्भमण्डितः फलपुष्पादिभिः सम्यक् विश्वग्वैतानराजितः चतुर्दिक्षु ध्वजारोपसपत्ताकः सुशोभनः सुभक्तिः सर्वथा कार्या सर्वानन्दविधायिनी सङ्कल्प्यमासनं दिव्यं शङ्करस्य परात्मनः वक्तुश्चापि तथा दिव्यमासनं सुखसाधनं श्रोतॄणां कल्पनीयानि सुस्थलानि यथार्हतः अन्येषां च स्थलान्येव साधारणतया मुने विवाहे यादृशं चित्तं तादृशं कार्यमेव हि अन्या चिन्ता विनिर्वार्या सर्वा शौनकलौकिकी उदङ्मुखो भवेत् वक्ता श्रोता प्राग्वदनस्तथा विक्रमः पादयोर्गेयो विरोधो नास्ति कश्चन अथवा पूर्वदिग्गेया पूज्यपूजकमध्यतः अथवा सम्मुखे वक्तुः
श्रोतॄणामाननं स्मृतं व्यासासनसमारूढो यदा पौराणिको द्विजः असमाप्तौ प्रसङ्गस्य नमस्कुर्यान् कस्यचित् बालो युवाथ वृद्धो वा दरिद्रो वापि दुर्बलः पुराणज्ञः सदा वन्द्यः पूज्यश्च सुकृतार्थिभिः नीचबुद्धिं च कुर्वीत पुराणज्ञे कथाचन यस्य वक्त्रोद्गता वाणी कामधेनुः शरीरिणाम् गुरवः सन्ति बहवो जन्मतो गुणतश्च वै परो गुरुः पुराणज्ञस्तेषां मध्ये विशेषतः भवकोटिसहस्रेषु भूत्वा वसीदताम् यो ददाति परामुक्तिं को अन्यस्तस्मात् परो गुरु पुराणज्ञः शुचिर्दक्षः शान्तो विजितमत्सरः साधुः कारुण्यवान् वाग्मी वदेत पुण्यकथामिमाम् आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकम् कथा शिवपुराणस्य वाच्या सम्यक् सुधीमता ये धूता ये च दुर्वृत्ता ये चान्ये विजिगीषवः तेषां कुटिलवृत्तीनामग्रे नैव वदेत् कथाम् न दुर्जनसमाकीर्णे न तु दस्युसमाव्रते देशे न धूर्तसदने वदेत् पुण्यकथामिमाम् कथाविरामः कर्तव्यो मध्याह्ने हि मुहूर्तकम् मलमूत्रोत्सर्जनार्थं तत्कथा कीर्तनान्नरै वक्त्राक्षीरं क्षौरं हि संकार्यं दिनादिर्वाग्व्रताप्तये कार्यं संक्षेपतो नित्यकर्मं सर्वं प्रयत्नतः वक्तुः पार्श्वे सहायार्थमन्यः स्थाप्यस्तथाविधः पण्डितः संशयेच्छेत्ता लोकबोधनतत्परः कथाविघ्नविनाशार्थं गणनाथं प्रपूजयेत् कथाधीशं शिवं भक्त्या पुस्तकं च विशेषतः कथां शिवपुराणस्य शृणुयादादरात् सुधी श्रोता सुविधिना शुद्धः शुद्धचित्तः प्रसन्नधी अनेककर्मविश्रान्तः कामादिषड्विकारान् स्त्रैणः पाखण्डवादी च वक्ता श्रोता न पुण्यभाक् लोकचिन्ता धनागारपुत्रचिन्ताभ्युदस्य च कथाचित्तः शुद्धमतिः सलभेत् फलमुत्तमम् श्रद्धाभक्तिसमायुक्ता नान्यकार्येषु लालसाः वाग्यताः शुचयो अव्यग्राः श्रोतारः पुण्यभागिनः
ये कथां पुण्यां शृण्वन्ति मां नराधमाः तेषां श्रवणजं नास्ति फलं दुःखं भवे भवे असम्पूज्य पुराणं ये यथा शक्त्या ह्युपायनै शृण्वन्ति मां कथां मूढा स्युर्दरिद्रा न पावनाः कथायां कथ्यमानायां गच्छन्त्यन्यत्र ये नरा भोगान्तरे प्रणश्यन्ति तेषां दारादि सम्पदः शोष्णीशमस्तकाये च शृण्वन्ति मां कथां नरा तत्पुत्राश्च प्रजायन्ते पापिनः कुलदूषकाः ताम्बूलं भक्षयन्तो ये शृण्वन्ति मां कथां नरा स्वाविष्ठां खादयन्ते तान्नरके यमकिङ्करा ये च तुङ्गासनारूढा शृण्वन्ति मां कथां नरः भुक्त्वा ते नरकान् सर्वंस्ततः काका भवन्ति ये वीरात्यासनारूढा शृण्वन्ति मां कथां शुभां भुक्त्वा ते नरकान् सर्वान् विषवृक्षा भवन्ति वै असम्प्रणम्य वक्तारं कथां शृण्वन्ति ये नराः भुक्त्वा ते नरकान् सर्वान् भवन्त्यर्जुनपादपः अनातुराः शयाना ये शृण्वन्ति मां कथां नरः भुक्त्वा ते नरकान् सर्वान् भवन्त्यजगरादयः वक्तुः समासनारूढा ये शृण्वन्ति कथामिमां गुरुतल्पं समं पापं प्राप्यते नरकैः सदा ये निन्दन्ति च वक्तारं कथां चैवां सुपावनीं भवन्ति शुनका भुक्त्या दुःखं जन्मशतं हि ते कथायां वर्तमानायां दुर्वादं ये वदन्ति हि भुक्त्वा ते नरकान् घोरान् भवन्ति गर्दभस्ततः कदाचिन्नापि शृण्वन्ति कथामेतां सुपावनीं भुक्त्वा ते नरकान् घोरान् भवन्ति वनशूकराः कथायां कीर्त्यमानयां विघ्नं कुर्वन्ति ये खलाः कूटयबदं नरकान् भुक्त्वा भवन्ति ग्रामशूकराः एवं विचार्य शुद्धात्मा श्रोता वक्त्रशुभभक्तिमान् कथाश्रवणहेतोर्हि भवेत् प्रीत्योत्यतः शुद्धि कथाविघ्नविनाशार्थं गणेशं पूजयेत् पुरा नित्यं सम्पाद्य संक्षेपात् प्रायश्चित्तं समाचरेत् नवग्रहांश्च सम्पूज्य सर्वतो भद्रदैवतं शिवपूजोक्तविधिना पुस्तकं तत्समर्चयेत् पूजनान्ते महाभक्त्या करो बद्ध्वा विनीतकः साक्षात् शिवस्वरूपस्य पुस्तकस्य स्तुतिं चरेत्
श्रीमच्छिवपुराणाख्यः प्रत्यक्षस्तं महेश्वरः श्रवणार्थं स्वीकृतोऽसि सन्तुष्टो भव वै मयि मनोरथो मदीयोऽयं कर्तव्यः सफलस्त्वया निर्विघ्नेन सुसम्पूर्णं कथाश्रवणमस्तु मे भवाब्धिमग्नं दीनं मां समुद्धर भवार्णवात् कर्मग्रहगृहीताङ्गं दासोऽहं तव शङ्कर एवं शिवपुराणं हि साक्षात् शिवस्वरूपकम् स्तुत्वा दीनवचः प्रोच्य वक्तुः पूजां समारभेत् शिवपूजोक्तविधिनावकारं च समर्चयेत् सपुष्पवस्त्रभूषाभिर्धूपदीपादिनार्चयेत् तदग्रे शुद्धचित्तेन कर्तव्यो नियमस्तदा आसमाप्ति यथाशक्त्या धारणीयः सुयत्नतः व्यासरूपप्रबोधाग्र्य शिवशास्त्रविशारद एतत् कथाप्रकाशेन मद्ज्ञानं विनाशये वरदं पञ्चविप्राणां कार्यं वै कस्य भक्तितः शिवपञ्चालमन्त्रस्य जपः कार्यस्य तैव सदा इत्युक्तस्ते मुने भक्त्या कथाश्रवणसद्विधिः श्रोतॄणां चैव भक्तानां किमन्यच्छ्रोतुमिच्छसि। इति श्रीस्कन्दे महापुराणे शिवपुराणमाहात्म्ये श्रवणविधिवर्णनं नाम षष्ठोऽध्यायः। ॐ नमः शिवाय। अथ सप्तमोऽध्यायः। शौनक उवाच सूत महाप्राज्ञधन्यस्त्वं सैव पुङ्गवः श्रावितेयं कथास्माकं मद्भुतेयं स्वभावः पुंसां शिवपुराणस्य श्रवणव्रतीनां मुने सर्वलोकहितार्थाय ददयाज्ञेयं वद। सूत उवाच नियमं शृणु सद्भक्त्या पुंसां तेषां च शौनक नियमात् सत्कथां श्रुत्वा निर्विघ्नफलमुत्तमम् पुंसां दीक्षाविहीनानां नाधिकारः कथाश्रवे श्रोतुकामैरतो वक्तुर्दीक्षाग्राह्या च तैर्मुनि ब्रह्मचर्यमधस्सुप्तिः पत्रावल्या च भोजनम् कथासमाप्तौ भुक्तिं च कुर्यान्नित्यं कथाव्रती आसमाप्तपुराणं हि समुपोष्य सुशक्तिमान् शृणुयाद्भक्तितः शुद्धः पुराणं शैवमुत्तमं घृतपानं पयःपानं कृत्वा वा शृणुयात् सुखम्
फलाहारेण वा श्राव्यमेकभुक्तं न वा हि तत् एकवारं हविष्यान्नं भुञ्ज्य देतत्कथाव्रती सुखसाध्यं यथा स्यात् तच्छ्रवणं कार्यमेव च भोजनं सुकरं मन्ये कथासु श्रवणप्रदम् नोपवासे वरश्चेत् स्यात् कथाश्रवणविघ्नकृत् गरिष्ठं द्विदलं दग्धं निष्पापांसमसूरिकां भावदुष्टं पर्युषितं जगज्जग्ध्वा नित्यं कृतावती वार्ताकं च कलिन्दं च चिचण्डं मूलकं तथा कूष्माण्डं नालिकेरं च मूलं जग्ध्वा कथाव्रती पलाण्डुं लसुनं हिडगुं गुञ्जनं मादकं हि तत् वस्तून्यामिषसंज्ञानि वर्जयेत्या कथाव्रती कामादिषड्विकारं च द्विजानां च विनिन्दनं पतिव्रता सतां निन्दां वर्जयेत्या कथाव्रती सत्यं शौचं दया मौनमार्जवं विनयं तथा औदार्यं मनसश्चैव कुर्यान्नित्यं कथाव्रती निष्कामश्च सकामश्च नियमात् शृणुयात् कथां सकामः काममाप्नोति निष्कामो मोक्षमाप्नुयात् दरिद्रश्च क्षयीरोगी पापी निर्भाग्य एव च अनपत्योऽपि पुरुषः शृणुयात् सत्कथामिमां काकबन्ध्यादयः सप्तविधा अपि खलस्त्रियः स्त्रवद्गर्भा च या नारी ताभ्यां श्राव्या कथापरा सर्वेषां कवडं कार्यं स्त्रीभिः पुंभिश्च यत्नतः एतच्छिवपुराणस्य विधिना च कथां मुने एतच्छिवपुराणस्य पारायणदिनानि वै अत्युत्तमानि बोध्यानि कोटियज्ञसमानि च एतेषु विधिना दत्तं यदल्पमपि वस्तु हि दिवसेषु वरिष्ठेषु तदक्षयफलं लभेत् एवं कृत्वा व्रतविधिं श्रुत्वेमां परमां कथां परानन्दयुतः श्रीमानुद्यापनमथाचरेत् एतदुद्यापनविधिश्चतुर्दश्याः समो मतः कार्यस्तदधनाढ्यैश्च तदुक्त फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनग्रह श्रवणेनैव पूतास्ते निष्कामाः सम्भवा मताः एवं शिवपुराणस्य पारायणमखोत्सवे समाप्ते श्रोतृभिर्भक्त्या पूजाकार्या प्रयत्नतः शिवपूजनवत् सम्यक् पुस्तकस्य पुरो मुने पूजाकार्याशु विधिना वक्तुश्च तदनन्तरं पुस्तकाच्छादनार्थं हि नवीनं चासनं शुभं समर्चयेत् तृणं दिव्यं बन्धनार्थं च सूत्रकम् पुराणार्थं प्रयच्छन्ति ये सूत्रं वसनं नवं
भोगिनो ज्ञानसम्पन्नास्ते भवन्ति भवे भवे वक्त्रदत्यान्महार्हाणि वस्तूनि विविधानि च वस्त्रभूषणपात्राणि दिव्यं बहुविशेषतः आसनार्थं प्रयच्छन्ति पुराणस्य च ये नराः कम्बलाजिनवासांसि मञ्चं फलकमेव च स्वर्गलोकं समासाद्य भुक्त्वा भोगान् यथेप्सितान् स्थित्वा ब्रह्मपदे कल्पं यान्ति शैवपदं ततः एवं कृत्वा विधानेन पुस्तकस्य प्रपूजनं वक्तुश्च मुनिशार्दूलमहोत्सवपुरस्सरं साहाय्यार्थं स्थापितस्य पण्डितस्य प्रपूजनं कुर्यात् तदनुसारेण किञ्चिदूनं धनादिभिः समागतेभ्यो विप्रेभ्यो दद्यादन्नं धनादिकं महोत्सवः प्रकर्तव्यो गीतैर्वाद्यैश्च नर्तनैः विरक्तस्य भवेच्छीता परे अहनि विशेषता गीता वाच्या शिवनोक्ता रामचन्द्राय या मुने गृहस्थश्चेत् भवेच्छ्राता कर्तव्यस्तेन धीमता होमः शुद्धेन हविषा कर्मणस्तस्य शान्तये रुद्रसंहितया होमः प्रतिश्लोकेन वा मुने गायत्रास्तन्मयत्वाच्च पुराणस्यास्य तत्त्वतः अथवा मूलमन्त्रेण पञ्चवर्णेन शैवतः होमाशक्तौ बुधो होम्यं हविर्दद्यात् तत् दोषयोः प्रशमार्थं च न्यूनताधिकताख्ययोः पठेच्च शृणुयाद्भक्त्या शिवनामसहस्रकं तेन स्यात् सफलं सर्वं सफलं नात्र संशयः यतो नास्त्यधिकं तस्मात् त्रैलोक्ये वस्तु किञ्चन एकादशमितान् विप्रान् भोजयेन्मधुपायसैः दद्यात्तेभ्यो दक्षिणां च व्रतपूर्णत्वसिद्धये शक्तौ फलत्रयमितस्वर्णेन सुन्दरं मुने सिंहविधाय तत्रास्य पुराणस्य शुभाक्षरं लिखितं वापि संस्थाप्य विधिना पुमान् सम्पूज्यावाहनाद्यैश्च ह्युपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यै पूजिताय यतात्मने आचार्याय शुधिर्दद्याच्छिवसन्तोषहेतवे तेन दानप्रभावेण पुराणस्यास्य शौनक सम्प्राप्यानुग्रहं शैवं मुक्तः स्यात् भवबन्धनात् एवं कृते विधाने च श्रीमच्छिवपुराणकं सम्पूर्णफलदं स्याद्वै भुक्तिमुक्तिप्रदायकम् इति ते कथितं सर्वं किं भूयः श्रोतुमिच्छसि श्रीमच्छिवपुराणस्य माहात्म्यं सर्वकामदं श्रीमच्छिवपुराणं तु पुराणतिलकं स्मृतं महच्छिवप्रियं रम्यं भवरोगनिवारणं ते जन्मभाजः खलु जीवलोके ये वै सदा ध्यायन्ति विश्वनाथं वाणी गुणान् स्तौति कथां शृणोति श्रोत्रद्वयं ते भवमुत्तरन्ति सकलगुणविभेदैर्नित्यं स्पष्टरूपं जगति च बहिरन्तर्भासमानं महिम्ना मनसि च बहिरन्तर्वाङ्मनोवृत्तिरूपं
परमशिवमनन्तानन्दसान्द्रप्रपत्ते इति श्रीस्कन्दे महापुराणे सनत्कुमार संहितायां शिवपुराणश्रवणव्रतीनां विधिनिषेधपुस्तक वक्त्रपूजनवर्णनं नाम सप्तमोऽध्यायः।